ॐ गोधागारं सुजलाय नमः। ॐ मनुरूपे सुगोदण्डाय नमः। ॐ पञ्चतन्मादशाय नमः। ॐ निदारुप्रभापूर्वमज्जतब्रह्माण्डमण्डलाय नमः। ॐ चम्पकासौपन्नासौगन्धगजाय नमः। ॐ श्रीगणगौरीमण्डिताय नमः। ॐ अष्टमी चन्द्राभिभाजलस्थलशोभिताय नमः। ॐ चन्द्रकलाङ्गाभगणाभिषेचकाय नमः। ॐ रणस्वरमङ्गलमाङ्गालिकतोरणचण्डिकाय नमः। ॐ लक्ष्मीपरिवाचलमुनिबलोमर्चनाय नमः। ॐ नवचम्पकपुष्पा बनासानिविराजिकाय नमः। ॐ ताराकाणसुरान्नासाभरणभासुराय नमः। ॐ कदम्बमञ्जरीवर्तकर्णकूर्मनोहराय नमः। सारङ्गयुगलीभूतगोनोटमण्डलाय नमः। ॐ परमाक्षरातप्रभावगोलभुवे नमः। ॐ नवृतं ब्रह्मसंस्कारसंसदाय नमः। ॐ सत्यविद्याङ्गुरुगारुबन्धुज्ज्वलाय नमः। ॐ गरुडेटकामोदमाकर्षदन्तराय नमः। रामाधुर्वन्नर्सद्गच्छप्ते नमः। ननुप्रभापूर्वमृगाभीष्मांसाय नमः। ॐ अनारुषादशु श्रीविराजदाय नमः। ॐ कामेश्वरमाङ्गल्यसूत्रशोभितगन्धराय नमः। ॐ गङ्गाङ्गद्गेयूर्गमनीयभुजान्विताय नमः। सर्वकेयोगचन्ताकुलोमुक्ताफलान्विताय नमः। ॐ कामेश्वरपरिमृतमृतस्तन्ये नमः। ॐ नाभ्यालवालोनमृताफलगुरुये नमः। ॐ लक्षरोमृताभानेमतमाय नमः। तन्भारधर्मर्थपट्टबन्धबलत्रयाय नमः। ॐ नारायणकौसुमूर्तभासुतगणेदत्ते नमः। चन्द्रकम्बरसनादां भूषिताय नमः। कामेश्वरासौभाग्यमातुदाय नमः। बालिकुण्डाराजन्त्वाभिराजिताय नमः। ॐ इदुगोपामृतङ्गिकाय नमः। ॐ गोडगुल्भाय नमः। ॐ गोडुदान्विताय नमः। नीलचन्द्रमोगुणाय नमः।